मध्यमाय चापकल्पाय च नमो जगन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिशवाय च नमः आशुचेनाय च सुरदाय च नमः सूराय च बिन्दिते च नमो वर्मिणे च वरोधिने च नमो भिल्मिने च कवचने च नमः श्रुताय च ततसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो दृष्णवे च प्रमृताय च नमो धूताय च प्रहिताय च नमो निशङ्किने च सुधुमते च नमस्ते च हरों हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवदाय च धूरेवदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च